कलयन्ति चिरं जगन्ति आनंद चिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि पन्तास्तु कोटिशतवत्सरसम्प्रसम्यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्र पदसिम्य विचिन्त्य तद्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय तन्ता अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषा सूक्तैर्यमेव निगमं प्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनंद चिन्मय रस प्रतिभाविताभिः काभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्चुरितभक्तिविलोचनेन सन्ताः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपम् गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानि अनेन तिष्ठन् नानावतारमकरोत् भुवनेषु किन्तु कृष्णः स्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि प्रभवतो जगदण्डकोटि कोटिष्वशेषवसुरादिविभूतिभिन्न तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि मायावियस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदविदायमाना सत्त्वावलम्ब्य परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मय रसात्मतया मनस्सु यप्राणिनां प्रतिफलं स्मरतानुवेद्य लीलायितेन भुवनानि जयद्रजस्वं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजधाम्नि तमे च तस्य देवी महेश हरिधाम सुरेषु तेषु देते प्रभावनि जया विहिताशयेन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलय साधन शक्तिरेखा छायेव यस्य भुवनानि विभक्ति दुर्गा इच्छानुरूपः यस्य सुदेश गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधि विकार विशेष योगा संजायते न हि तथा पृथगस्ति वेदो यशंभुरामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाचिरेव हि दशान्तरमभ्युपेत्य दीपायते विरुद्धेषु समानधर्मा यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यत्पावनान्नवजले भजति स्म योगा निद्रावलम्बजगदण्डशरोमकूपः आधारशक्तिमवलम्ब्य परां समूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिष्कसितकालमहावलम्ब्य जीवन्ति लोकविभजा जगदण्डनाथा विष्णुर्महांसयस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि आस्वाद्यतास्म सकलेषु निजेषु तेजः स्वीयं प्रकटयत्वपि तद्वतत्र ब्रह्माय एष जगदण्डनिदानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विहाय कुम्भा द्वन्द्वे प्रणामसमये शरणादिराजः विधिनाद्विमन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महीगगनमम्बुमरुद्दिशश्च कालस्तथात्ममनसि
जगत्त्रयाणि यस्मात् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि। यच्चक्षुरेषु सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजः यस्याज्ञया भवति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि। धर्मोतपापनिचयश्रुतयस्तवांसि ब्रह्मादिकीटपटगापतयश्च जीवः यद्दत्तमात्रविभवप्रकटप्रभावः गोविन्दमादिपुरुषं तमहं भजामि। यस्त्विन्द्ररूपमथवेन्द्रभवसकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि। यं क्रोधकामसहजप्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावै सञ्चिन्त्य तस्य सदृशं परमानुरेते गोविन्दमादिपुरुषं तमहं भजामि। श्रिया कान्ता कान्ता परमपुरुषा कल्पतरवो ध्रुवा भूमिश्चिन्तामणि गणमयितोऽयमृतम् तथागानं नाट्यं गानमनीयं श्रीप्रियसखी चिदानन्दं ज्योति परमपि तदा स्वाद्यमपि च स यत्र क्षीराब्धिश्रवति सुरभिभ्यश्च सुमहान् विदेशाद्वाप्यो वा व्रजति न हि यत्रापि समयः भजे श्वेतद्वीपं तमहमिव गोलोकमिति यं विदन्तस्ते सन्ताक्षितिरचाराकटिपये हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा